यदेव नजमेन मदन्वयानाम् आद्यश्रः कवतेर्वकुलाभिरामं श्रीमत्तदङ्ग्रमं प्रणमामि मोर्ध्ना बोधं धरश्च महदाक्वय भट्टनाथ श्रीभक्तचारकुलशेखरयोगिवाः भक्तास्मि नित्यम् अस्मदाचार्यभ्यो नमः। अशेषे हे परिषतु नमः सदसे नमः सदसस्पतजे नमः चक्षुषे नमो दिवे नमः पृथिवी सप्रतसभां मे गोपाय एतसभ्या महान्तो न गृह्णन्तु निर्विघ्नेन प्रथमावाप्तिरस्तु। ओम मम आग्ने वृत्वा विहवे स्वस्तु भजन्वेन्धारास्तुनपुरेम मत्यन्नमन्तां प्रतिदश्चतस्रस्वयाध्यक्षेण इन्द्रावन्दो वरदो विष्णुरग्निः ममान्तरिक्ष वरगो भवस्तु भक्त्यं वादस्तु मे अस्तु येनो मानिका अङ्गतवक्षक्षो सनः प्रयाजैहर्यस्तु प्रणयेन्द्रमानो नीरिडोमापराधाः येन स्वपत्ना अवते भवन्त्विन्द्राग्निभ्यामुपबाधामहेतान् वसवो रुद्रा आदित्यावपरिस्पृशं मोग्रं चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममतो हवामहे योगजद्धनजिदश्वजिद्यः यमन्नो यज्ञं विहवेजुरस्वास्य कर्मो हरिवो मेदिनं द्वा देवीं वाचमजनयन्त देवास्तां विश्वरूपास्तु स्वप्रतिष्ठितमस्तु ब्रह्मादीनां गुरुं पूर्वम् इन्दिरा गृहमेधिनं पाञ्चरात्र प्रभक्तारं वन्दे नारायणं प्रभं विश्वक्सेनं तथादार्क्ष्यं भरद्वाजं कपिञ्जलं वसिष्ठादिमुनिं वन्दे पाञ्चरात्र प्रवर्तकान् वन्दे लक्ष्मीपतिं देवं शङ्खचक्रगदाधरं विद्यामूर्तिं हयग्रीवं शब्दार्थज्ञानलब्धये अभङ्गरकुलाधानस्थूललक्षत्वमीयुषे तुङ्गाय महसे तस्मै तुरङ्गाय मुखे नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्वरदवक्त्राद्याः पारडद्याः परश्चदं विघ्नं निघ्नन्ते सततं विश्वक्सेनं तमाश्रये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेङ्घ्रेकं स्मरामि यत्र योग मम ऋणबाध शत्रुबाध ग्रहबाध सर्वबाध निवृत्त्यर्थं सर्वदोष परिहार अर्थं समस्त सन्मंगल अवाप्त्यर्थं सकल सौभाग्य सिद्ध्यर्थं आध्यात्मिक आधिदैविक आदिभौतिक तापत्रय निवारण अर्थं मम सर्व अभीष्ट सिद्ध्यर्थं चिंतित मनोरथ सिद्ध्यर्थं श्रीदेवी भूदेवी समेत श्री प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रह प्रसाद सिद्ध्यर्थं अष्टोत्तर शत संहितागार श्री पांचरात्र आगम दिव्य आगम उक्त प्रकारेण श्री प्रसन्न वेंकटेश्वर स्वामी कल्याण महोत्सवम् आचार्य मुखेन करिष्ये। మీరు కళ్యాణోత్సవం ఎందుకు చేయాలనుకుంటున్నారో మనసులో స్వామివారికి సంకల్పం చేసుకొని స్వామివారికి నమస్కారం చేసుకొని ధ్యానం చేసుకోండి. ఆదో నిర్విఘ్నే ప్రథమావాప్త్యర్థం విశ్వక్సేనారాధనం కరిష్యే తదంగా మచ్చరీర సత్యర్థం దత్తద్రవ్య సత్యర్థం మాతృ సత్యర్థం కేవైష్ణవై మహాజనై సహ వాసుదేవ పుణ్యాహ వాచనం కరిష్యే తదంగా పాత్రాసాధనం కరిష్యే వృద్ధన్యాది పాత్రాణి దైవదాయ ఓం వరుణాయ నమః आधारादिपात्राणि दैवताय पृथ्वी नमः त्रिपादकादिपात्राणि देवताय त्रेतायुगाय नमः जमं मे वृणस्व देहो मध्याय प्रजात्वाम वत्सराजनेतत्वाय विब्रह्मण वन्दमानसदाय आस्तेजमानो हविर्भिः सहेणमानो वृणेः भवद्रुजकं समानाय प्रमोदीः तं वाजवेर्मः सूर्यमनुज्ञेदाय अमृतेन लाभयं सर्भे नमः आपो वायुकं सर्वं विश्वा भूतान्यापः प्राणावा आपः पशवः
आवो नमावो प्रथमावो विराडाव स्वराडावश्चन्दावश्यावो ज्योतिवश्यावो वेदोगश्याव सत्यवाव सर्वा देवता आवो भौर्भवस्वराव ओम गंगेजुमनेचैव गोदावरी सरस्वती नर्मदे सिन्धु कावेर्योजले तुंगनिधिङ्गुरु प्रचोदकैर्भूजाद्रव्याणकं प्रोक्ष ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम श्रीयादपञ्चपात्रदेवताभ्यो नमः विरजानदीं ध्यात्वा ओम विरजानद्यै नमः दिव्यपरिमलश्रीगन्ध पुष्प दीपादि पितरोपचारान् समर्पयेत्। अष्टाक्षर्य सप्तवारभवन्त्या ओम विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। सर्वाणि प्रोक्ष्य కళ్యాణోత్సవం